मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं पूर्वं पाठितं वर्तते। सुधी उपास्यः इत्यवस्थायां सुधी इत्यत्र ईकारस्य इको यणचि इत्यनेन यण् आगतः। तदा सुधयु उपास्यः इति संजातः। अनन्तरं सुधयु इत्यत्र विद्यमानधकारस्य अनचिच इति सूत्रेण द्वित्वं भवति इत्युक्तवन्तः। द्वित्वे तावत् सुधधयु उपास्यः इति द्विधकारं रूपं संजातम्। अस्मिन् उपरि कश्चन प्रश्नः इदानीम् अत्र वदति, भोः अत्र अनचिच इति सूत्रेण द्वित्वं भवति इत्युक्तवन्तः। परन्तु अनचिच इति सूत्रे तावत् किमुक्तवन्तः? अचपरस्य यरः द्वे वा स्तः न तु अचि इति। न तु अचि अर्थात् अच् परे न विद्यते चेत् तदा एव द्वित्वं भवति इत्युक्तवन्तः। अच्परकत्वं न स्यादिति। एवञ्च प्रकृते सुधयु इत्यत्र धकारात् परे यकारः वर्तते इति कृत्वा तत्र धकारस्य द्वित्वं भवति इत्युक्तवन्तः। परन्तु तत्र धकारस्य द्वित्वं न भवति इत्याशङ्कते। कुतः इत्युक्ते, भोः तत्र यकारः तावत् इकारस्य स्थाने आगतः वर्तते। यद्यपि इकारः आसीत् तत्र सुधी इत्यत्र ईकारः, एवञ्च ईकारस्थाने यकारः आगतः। यकारस्य किं कुर्मः? स्थानिवद्भावं चिन्तयामः। यदा स्थानिवद्भावः वर्तते तदा यकारः अपि इकारवद् भवति। एवञ्च इकारः एव वर्तते इति कृत्वा तत्र द्वित्वं न भवति इत्याशङ्कते। भोः तत्र स्थानिवद्भावः कथं भवति इत्युक्ते तत्र सूत्रं वक्ति स्थानिवदादेशो अनल्विधौ इति। स्थानिवदादेशो अनल्विधौ, स्थानिवत् आदेशः अनल्विधौ इति त्रिपदात्मकं सूत्रं वर्तते। सूत्रस्य अयमभिप्रायः आदेशः स्थानिवत् स्यात् न तु स्थान्यलाश्रयविधौ इति। अत्र स्थानि इति पदस्य आवृत्तिः भवति, द्विरावृत्तिः। एवञ्च आदेशः स्थानिवत् इत्यत्रापि स्थानि इत्यस्ति। एवं न तु स्थान्यलाश्रयविधौ इत्यत्रापि स्थानि इत्यस्ति। एवञ्च द्विरावृत्त्या व्याख्यानं कुर्वन्ति। तथा च आदेशः स्थानिवत् स्यात् न तु स्थान्यलाश्रयविधौ इति सूत्रार्थः। अत्र न तु स्थान्यलाश्रयविधौ इति कथं लब्धः इति चेत् अनल्विधौ इति सूत्रे वर्तते। अनल्विधौ इत्यस्य विग्रहवाक्यम् एवं भवति, अलः विधिः अल्विधिः न अल्विधिः अनल्विधिः तस्मिन् अनल्विधौ इति। अनन्तरं पश्यामः, तत्र व्याख्यानान्तरमपि विद्यते, तत्तु अनन्तरं पश्यामः। इदानीम् आदेशः स्थानिवत् स्यात् इत्युक्तवन्तः। आदेशः स्थानिवत् भवति इति। अत्र सूत्राणि अहं पूर्वमेव उक्तवान्। सूत्राणि षड्विधं सूत्रलक्षणम् इति कथयन्ति। षड्विधानि भवन्ति सूत्राणि। अर्थात् संज्ञा च परिभाषा च विधिः नियम एव च अधिकारोतिदेशश्च सूत्रं षड्विधं मतम् इति। षड्विधं सूत्रलक्षणम् अर्थात संज्ञा च परिभाषा च विधिः नियम एव च
एवं ज्ञायते खलु संज्ञा च परिभाषा च सूत्राणि षड्विधानि भवन्ति सामान्यतः अर्थात प्रथमतः संज्ञा संज्ञाविधायकानि सूत्राणि संज्ञाप्रकरणे एव आगतानि जानन्ति तुल्यास्य प्रयत्नं सवर्णम् इत्यादि सूत्राणि संज्ञाविधायकानि सूत्राणि भवन्ति एवं संज्ञा च परिभाषा सूत्राण्यपि जानन्त्येव परिभाषा प्रकरणे आगतानि वर्तन्ते विधिः नियम एव च विधिसूत्रं वर्तते इको यणचि इति विधीयते अर्थात इकः स्थाने यण् विधीयते अतः विधिसूत्रम् इति कथ्यते इको यणचि इत्यादि सूत्राणि विधिसूत्राणि अनन्तरं नियम एव च नियमसूत्रं तावत् संज्ञाप्रकरणे एव आगतं वर्तते तत्र तपरस्तत्कालस्य इत्यस्ति सूत्रं तपरस्तत्कालस्य इति सूत्रं किं वक्ति तः परः यस्मात् सः तात्परश्च अर्थात् कुत्र भवति अर्थात् तकारः यदि तकारस्य ग्रहणं कुर्मः तर्हि किं भवति सः समकालस्यैव संज्ञा भवति इति तत्र नियमं करोति अतः नियमसूत्रम् इति कथ्यते एवं अधिकारसूत्रम् इत्युक्ते अधिकारः अतिदेशश्च अधिकारः नाम अधिकारसूत्रं नाम तदपि संज्ञाप्रकरणे आयातं पूर्वत्र सिद्धम् इत्यस्ति अधिकारोऽयम् इति कथ्यते तत्र एवञ्च अधिकारसूत्रम् अनन्तरम् अतिदेशसूत्रम् इति वर्तते अतिदेशसूत्रम् इत्युक्ते अतिदेशसूत्रं तावत् इदमेव अर्थात् स्थानिवदादेशो अनल्विदौ इति सामान्यतः सर्वत्र व्याकरणशास्त्रे सामान्यतः अतिदेशसूत्रं नाम तत्र वत् इति पदं भवत्येव सामान्यनियमः स्थानिवत् इत्यस्ति पश्यतु तत्र कोलाहलः वर्तते तूष्णीम् उपविशन्ति इति वदन्ति एवञ्च स्थानिवत् इति अतिदेशसूत्रं नाम सर्वत्रापि वत् इति प्रत्ययः भवत्येव इति नियमः सामान्यतः एवञ्च अतिदेशसूत्रम् इति कथ्यते अतिदेशसूत्रं नाम यस्मिन् आरोपं कृत्वा वदन्ति अर्थात आरोपं कृत्वा यदि वदामः उदाहरणार्थं दास्यामि लौकिक उदाहरणं दास्याम्यहम् इदानीं भवन्तं दृष्ट्वा भवन्तम् आर्यन् महोदयः वर्तते तं दृष्ट्वा अहं वदामि रामवद्वर्तते इति रामवद्वर्तते इत्युक्ते कः अर्थः स एव रामः इत्यर्थः वा रामः इति न परन्तु रामे गुणाः वर्तन्ते सद्गुणाः वर्तन्ते रामे तादृशगुणवान् भवति एषः इत्यभिप्रायः अर्थात् एषः एव रामः इति न वदामः अपि तु रामे विद्यमानगुणान् आश्रित्य अर्थात् गुणम् आश्रित्य रामे विद्यमानगुणम् आश्रित्य अयं रामः इति कथ्यते एवञ्च रामे विद्यमानगुणस्य गुणानाम् आरोपः क्रियते इदानीं कश्चन बहु क्रूरवान् भवति क्रूरः वर्तते कश्चन सः तं क्रूरं दृष्ट्वा किं वदामः एषः रावणः इति वदामः रावणः इत्युक्ते सः रावणः किं न रावणः सः अपि तु अरावणे रावणः इति प्रयोगः क्रियते यद्यपि सः न रावणः अरावणः वर्तते अथापि तस्मिन् रावणः इति पदस्य प्रयोगं कुर्मः तावता कः अर्थः तत्र रावणे विद्यमान क्रौर्यादि दुष्टगुणवान् एषः इत्यभिप्रायः वर्तते एवञ्च रावणे विद्यमान क्रौर्यादिगुणः अस्मिन् आरोप्यते इत्यर्थः अस्मिन् आरोप्यते एवञ्च
तथा च अयमेव अर्थात् स्थानिवत् नाम अत्रापि लौकिक उदाहरणेन एवमेव भवति। स्थानिवत् इत्युक्ते स्थाने यद्भवति अर्थात् स्थानीभूत यः वर्णः वर्तते तस्मिन् विद्यमानधर्माः अत्रापि भवन्ति इत्यभिप्रायः। अयम् अभिप्रायः। अर्थात् उदाहरणार्थम् इदानीं पश्यामः। इदानीं रामाय इति वर्तते। रामाय इति रूपं। रामाय इत्यत्र राम ङे इति प्रत्ययः, चतुर्थी विभक्तेः प्रत्ययः ङे इति। तत्र ङेर्यः इति सूत्रेण यकारः भवति, ङेयः ङेर्यः इति। एवञ्च राम य इत्यवस्थायाम् अत्र किं भवति, सुपिच इति सूत्रेण दीर्घः भवति। राम इत्यत्र मकारोत्तर अकारस्य दीर्घः, कुकुतः तत्र यङादौ सुपि परे दीर्घः, अतः अङ्गस्य दीर्घः इति कथयति। एवञ्च दीर्घः भवति इत्युक्ते अत्र यङादौ सुपि परे यकारः यङादिः वर्तते, परन्तु तत्र सुप्त्वं नास्ति। तस्मिन् सुप्त्वधर्मः विद्यते वा? तस्य नास्ति। कुतः? सुप्सु अर्थात् सुप्रत्ययेषु यकारः पठितः वा? यकारः नास्ति कुत्रापि। सु औजस् अम् औषस् इत्यादिषु यकारः कुत्र वर्तते? नास्ति तत्र यकारः, अतः तस्य सुप्त्वं नास्ति। अर्थात् सुप्त्वधर्मस्य अभावात् यङादित्वेपि तत्र किम् उक्तवन्तः, यङादौ सुपि परे अतः अङ्गस्य दीर्घः, परन्तु यङादित्वं वर्तते परन्तु सुप्त्वं नास्ति इति कृत्वा तत्र दीर्घः न स्यात्। अतः तत्र किं कुर्मः, स्थानिवदादेशो अनल्विदौ इति सूत्रं स्वीकुर्मः। अर्थात् आदेशः स्थानिवत् स्यात् इत्यर्थः। आदेशः स्थानिवत् स्यात् इत्युक्ते आदेशः अत्र यकारः, ङेर्यः इति सूत्रेण यकारः आगतः। सः यकारः किं भवति, स्थानिवद् भवति। स्थानिवद् भवति इत्युक्ते कः अभिप्रायः, स्थान् अर्थात् स्थानि नाम तत्र ङे इति ङे वर्णः, तस्य किं वर्तते, सुप्त्वधर्मः तत्र वर्तते तस्मिन्। एवञ्च तादृशसुप्त्वम् अस्यापि विद्यते इति स्वीकुर्मः। स्थानिवद् भवति इत्युक्ते तत्र विद्यमानधर्मः अत्र आरोप्यते इत्यर्थः। एवम् अवगतं खलु? यथा अरावणे रावण इति पदप्रयोगं कुर्मः चेत् तत्र कः अभिप्रायः, रावणे विद्यमानक्रौर्यादिगुणः अत्रापि वर्तते इत्यभिप्रायः। एवमेव यकारः सुप् इत्युक्ते यद्यपि नास्ति तथापि स्थाने अर्थात् स्थानिवत् वर्तते इत्युक्त्वा, अर्थात् आदेशः स्थानिवत् भवति इत्युक्ते स्थानिनि कः धर्मः वर्तते, सः धर्मः अत्र आरोप्यते, सुप्त्वधर्मः आरोप्यते। एवञ्च सुप्त्वधर्मः आरोप्यते इति कृत्वा, सुप्त्वं वर्तते इति कृत्वा तत्रापि किं भवति, दीर्घः आगच्छति। तदा किं भवति, रामाय इति रूपं सिद्ध्यति। एवम् अवगतं खलु? एवं सम्यक् अवगतं? अनन्तरम् इदानीं तत्र आदेशः स्थानिवत् स्यात् न तु स्थान्यलाश्रयविधौ इत्यस्ति। अत्र अनल्विधौ इत्यस्ति। अनल्विधौ इति अनल्विधौ इत्यस्य अल्विधिः, अत्र अल्विधिः चतुर्धा विद्यते। अल्विधिः चतुर्धा अर्थात् अल्विधिः इत्यस्य विग्रहवाक्यं चतुर्धा कुर्वन्ति अल्विधिः। इदानीं पश्यन्तु, एतस्यापि अहं लौकिक उदाहरणं दास्यामि। अर्थात् स्थान्यलाश्रयविधौ तत्र आदेशः स्थानिवत् न भवति इत्यभिप्रायः। अनन्तरं तस्य लौकिकस्य उदाहरणं दास्यामि। पश्यन्तु इदानीम् अल्विधिः इति अल्विधिः इत्यस्य विग्रहवाक्यं चतुर्विधः वर्तते। चतुर्विधं तत्र पश्यन्तु, प्रथमतः अलाविधिः अल्विधिः, अलाविधिः अल्विधिः तृतीया तत्पुरुषः, अलाविधिः अल्विधिः। एवं
अलपरस्य विधिः अल्विधिः पंचमी तत्पुरुषः अलपरस्य विधिः अल्विधिः एवं अलह विधिः अल्विधिः षष्ठी तत्पुरुषः एवं अलिविधिः अल्विधिः अयं सप्तमी तत्पुरुषः एवञ्च चतुर्थ अलाविधिः अल्विधिः अलपरस्य विधिः अल्विधिः अलह विधिः अल्विधिः अलिविधिः अल्विधिः न अल्विधिः अनल्विधिः इति तस्मिन् अनल्विधौ इति अत्र विग्रहवाक्यं चतुर्धा कृत्वा न अल्विधिः इति कर्तव्यम्। अत्र अल्विधौ स्थानिवद्भावः नास्ति इत्युक्तवन्तः। कुतः इत्युक्ते पश्यतु अलाविधिः अल्विधिः अलाविधिः इत्यत्र अस्य उदाहरणं भवति व्यूढोरस्केन इति व्यूढोरस्केन इति उदाहरणं। तत्र व्यूढोरस्केन इत्यत्र व्यूढोरः एव व्यूढोरस्कः तेन व्यूढोरस्केन इति रूपं भवति। व्यूढोरः एव व्यूढोरस्कः तेन व्यूढोरस्केन इति। अत्र व्यूढोरः एव व्यूढोरस्कः यद्यपि व्यूढोरः इत्यत्र विसर्गः आसीत् यदा ककारस्य आदेशः भवति तदा विसर्जनीयस्य सः इति सकारः आगत्य व्यूढोरस्क इति भवति व्यूढोरस्केन इति रूपं भवति। इदानीम् अत्र प्रश्नः भोः व्यूढोरस्केन इत्यत्र या नकारः वर्तते यः नकारस्य अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रेण नत्वं स्यात् इति नत्वं स्यात्। भोः तत्र किम् उक्तवन्तः अड्व्यवाये नत्वं भवति इति। अड्व्यवाये अर्थात् अट् कवर्ग पवर्ग नुम् एतैः व्यस्तैः यथासम्भवं मिलितैश्च रसाभ्यां परस्य नस्य नः स्यात् इति। तथा च तत्र अडादिव्यवधाने एव तत्र किं भवति तत्र नकारः भवति परन्तु अत्र व्यूढोरस्केन इत्यत्र सकारस्य व्यवधानं वर्तते। सकारस्तावत् अडादिषु नान्तर्भवति अन्तर्भवति वा अट्सु नान्तर्भवति हयवरट् इति पर्यन्तमेव भवति ऐवुण् इत्यारभ्य। एवञ्च सकारः अट्सु नान्तर्भवति इति कृत्वा तत्र सकारस्यापि व्यवधानं वर्तते इति कृत्वा तत्र नत्वं न भवति इति। भोः तथापि तत्र सकारः कस्य आदेशत्वेन आगतः विसर्गस्य आदेशत्वेन आगतः। विसर्गः तावत् अट्सु अन्तर्भवति विसर्गः। भोः अट्सु विसर्गः कुत्र वर्तते इत्युक्ते तत्र उत्तरत्र वदति उत्तरत्र आगच्छति तत्र विसर्गस्य अट्सु अपि पाठः कृतवान् महर्षिः पाणिनिः इति उत्तरत्र व्याख्यानं कुर्वन्ति। अतः अट्सु अपि अन्तर्भवति इत्येव स्वीकुर्वन्तु। एवञ्च विसर्गः अट्सु अन्तर्भवति विसर्गस्य आदेशः आगतः अयं सकारः अतः सकारस्य यदि स्थानिवद्भावं स्वीकुर्मः आदेशः स्थानिवत् स्यात् इति स्थानिवद्भावं स्वीकुर्मश्चेत् सकारः किं भवति विसर्गवद् भवति। एवञ्च विसर्गवद् भवति इति कृत्वा विसर्गः वर्तते इति कृत्वा अड्व्यवधानं वर्तते इति कृत्वा तस्य नत्वं स्यात् नकारस्य नत्वं स्यात् इति चेत् तत्र वक्ति भोः अल्विधौ स्थानिवद्भावः नास्ति इति। कथम् अलाविधिः इति अलाविधिः इत्युक्ते अलमाश्रित्य विधिः इत्यर्थः अलमाश्रित्य विधिः इति। एवञ्च अत्र किं कुर्वन्ति अलमाश्रित्य अर्थात् अलमाश्रित्य इत्युक्ते स्थानीभूत अल्लाम विसर्गः स्थानीभूत अल्लाम विसर्गः तम् आश्रित्य कः विधिः नत्वविधिः क्रियते। तथा च अलमाश्रित्य विसर्गमाश्रित्य अर्थात् स्थानीभूत विसर्गमाश्रित्य तत्र नत्वविधिः क्रियते इति कृत्वा तत्र स्थानिवद्भावः नास्ति। अतः स्थानिवद्भावस्य अभावात् तत्र नत्वं न भवति इत्यभिप्रायः। एवं अनन्तरं विद्यते अलपरस्य विधिः इति तत्रापि स्थानिवद्भावः नास्ति।
कुतः इत्युक्ते तस्य उदाहरणं भवति द्यौः इति। द्यौः इति अत्र दिवु इति वकारान्तः शब्दः। दिवु इति शब्दः वर्तते। दिवु इति शब्दस्य सुप्रत्ययः भवति। सुप्रत्ययः स्वौजसमौट् इत्यादि सूत्रेण सुप्रत्ययः। एवञ्च दिवु सु इत्यस्ति। दिवु सु इत्यवस्थायां तत्र किं भवति, दिव औत् इति सूत्रं वर्तते। दिव औत् इति। दिव औत् इति सूत्रेण दिवः वकारस्य औकारः आदेशः भवति। तदा किं भवति, दिवु इत्यत्र वकारः गच्छति, औकारः आगच्छति। अनन्तरं दि औ इत्यवस्थायां यणागत्य दि इत्यत्र विद्यमान इकारस्य यण् भवति। यणि तदा किं भवति, द्यौ इति रूपं भवति। द्यौ सु इत्यस्ति। द्यौ सु इत्यवस्थायां तत्र आक्षेपः, भोः हल् ञाभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रेण हलन्तात् परे विद्यमानस्य सुप्रत्ययस्य लोपः भवति इति तत्र वक्ति। हल् ञाभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रेण। एवञ्च तत्र सु इति प्रत्ययः वर्तते। द्यौ सु इति तस्य प्रत्ययस्य लोपः स्यात् इति। तत्र लोपः स्यादित्युक्ते, भोः हल्न्याभ्यो इति सूत्रे किमुक्तवन्तः, हलपरस्य हल्वर्णात् परे विद्यमानस्य सुप्रत्ययस्य लोपः इति। परन्तु अत्र तु औकारः वर्तते। द्यौ सु इत्यत्र औकारः वर्तते। औकारात् परे सकारः विद्यते। तत्कथं लोपः भवति इत्युक्ते, तत्र स्थानिवद्भावं स्वीकुर्मः। स्थानिवद्भावं कुतः, वकारस्य स्थाने औकारः आगतः। वकारस्य स्थाने औकारः आगतः चेत् तदा किं भवति, औकारः स्थानिवद् भवति इत्युक्ते वकारवद् भवति। अर्थात् वकारः वर्तते इति कृत्वा तत्र स्थानिवद्भावम् आश्रित्य वकारात् परे सुप्रत्ययः वर्तते इति लोपः स्यात् इत्यभिप्रायः। तदा वदति, भोः अल्विदौ स्थानिवद्भावः नास्ति। कुतः, अयम् अल्विधिः। अल्विधिः नाम अलपरस्य विधिः। अलपरस्य विधिः इत्युक्ते अलः। अलः नाम स्थानीभूत वकारः। तत्परस्य विधिः नाम तत्परे विद्यमानस्य, परे विद्यमानस्य इत्युक्ते सु इति सुप्रत्ययस्य लोपविधिः क्रियते। अतः अलपरस्य विधिः अयं विधिः इति कृत्वा तत्र स्थानिवद्भावः नास्ति। स्थानिवद्भावस्य अभावे तत्र औकारः वकारवद् न भवति इति कृत्वा तत्र लोपः न भवति इत्यभिप्रायः। द्यौः इति विसर्गः आगत्य, ऋत्वविसर्गः आगत्य तत्र रूपं सिद्ध्यति। अयम् अलपरस्य विधिः इत्यस्य उदाहरणं भवति। अनन्तरम् अलः विधिः इत्यस्ति। षष्ठी तत्पुरुषः अलः विधिः। अलः विधिः अत्रापि स्थानिवद्भावः नास्ति। कुतः इत्युक्ते, अलः विधिः इत्यस्य उदाहरणं भवति द्युकामः इति। द्युकामः तत्र दिवं कामयते इति द्युकामः इति। तत्र दिवु इत्यस्ति, दिवु काम इत्यस्ति। दिवु काम इत्यवस्थायां दिवु इत्यत्र विद्यमान वकारस्य दिव उत् इति सूत्रं वर्तते। दिव उत् इति सूत्रेण किं वक्ति, तत्र दिव उत् इति सूत्रेण दिवः वकारस्य उकारः भवति इत्युक्तवन्तः। वकारस्य उकारः भवति इत्युक्ते तदा उकारः आगत्य यण् आगत्य द्युकाम इति द्युकाम इति रूपं भवति। परन्तु अत्र आक्षेपः वर्तते, द्युकाम इत्यत्र उकारस्य लोपः स्यात् इति। द्यु इत्यत्र विद्यमान उकारस्य लोपः। कुतः इत्युक्ते, तत्र सूत्रं वर्तते लोपो व्योर्वलि। वलिपरे व्योः वकार यकारयोः लोपः भवति इत्यभिप्रायः। वकार यकारयोः लोपः भवति वलिपरे इति। तत्र द्यु इत्यत्र उकारात् परे कामः इत्यत्र ककारः वल्वर्णः वर्तते। अतः पूर्वे विद्यमानस्य लोपः स्यादिति। अलः लोपः। तत्र लोपः स्यादित्युक्ते, भोः तत्र
ಲೋಪೋ ವ್ಯೋರ್ವಲಿ ಇತಿ ಸೂತ್ರೇಣ ಲೋಪಃ ಉಕ್ತವಂತಃ ಕಸ್ಯ ವಕಾರ ಯಕಾರಯೋಃ ಪರಂತು ವಕಾರಃ ನಾಸ್ತಿ ಯಕಾರಃ ನಾಸ್ತಿ ಇತಿ ಚೇತ್ ತತ್ರ ಸ್ಥಾನಿವದ್ಭಾವಂ ಸ್ವೀಕುರ್ಮಃ ಕುತಃ ಉಕಾರಃ ತಾವತ್ ಕಸ್ಯ ಆದೇಶಃ ಆಗತಃ ಉಕಾರಃ ವಕಾರಸ್ಯ ಆದೇಶಃ ಆಗತಃ ವಕಾರಸ್ಯ ಇತಿ ಕೃತ್ವಾ ಸ್ಥಾನಿವದ್ಭವಂ ಯದಿ ಆಶ್ರಯಂ ಕುರ್ಮಃ तदा किं भवति वकारवत् भवति इति कृत्वा तस्य लोपः स्यात् इति चेत् भोः तत्र लोपः न भवति कुतः आलाः विधिः वर्तते अयम् आलाः विधिः नाम आलाः अर्थात् आलाः नाम उकारस्यैव स्थानीभूत अल्वर्णस्यैव स्थानीभूतस्यैव वर्णस्य आलाः वकारस्य लोपविधिः अयम् अतः तस्य लोपः न भवति इत्यभिप्रायः अनल्विदौ इति निषेधात् इत्यभिप्रायः एवमेव अलिविधिः इत्यस्ति अलिविधिः सप्तमी तत्पुरुषः अलिविधिः अल्विधिः तत्र उदाहरणं भवति क इष्टः इति क इष्टः इत्यत्र तत्र किं भवति यद्यपि इष्टः इति रूपं तावत् कथं सिद्ध्यति इत्युक्ते यजदेवपूजासङ्गतिकरणदानेषु इति धातुः वर्तते तत्र यजधातुः यज इत्यस्ति यजधातोः किं भवति वचिस्वपि यजादीनां किति इति सूत्रेण वचिस्वपि यजादीनां किति इत्यस्ति सूत्रं तेन सूत्रेण किं भवति तत्र इकारः भवति अर्थात् यज इत्यत्र विद्यमान यकारस्य इकारः अर्थात् संप्रसारणं भवति संप्रसारणम् इग्गणः संप्रसारणं यणस्थाने यदि इग्वर्णः आदेशः भवति तत् संप्रसारणम् इति कथ्यते तथा च इकारः आगच्छति संप्रसारण इति पूर्वरूपम् आगत्य इज इति भवति इज इत्यवस्थायाम् इज तप्रत्ययः तप्रत्यये तावत् त इति शिष्यते ता इति तदा किं भवति इज इत्यवस्थायाम् इज ता इत्यवस्थायां तत्र व्रश्च ब्रज्ज सृज मृज यजराजब्राज छशांशः इति सूत्रं वर्तते तेन सूत्रेण व्रश्च ब्रज्ज सृज मृज यज यज इत्यस्ति ततः यज इत्यत्र विद्यमान जकारस्य षत्वम् आगच्छति एवञ्च षत्वे सति किं भवति तत्र इष इति भवति इष्टः इति रूपं सिद्ध्यति अनन्तरम् इष्टः इति इदानीं कः इष्टः इत्यस्ति कः इष्टः इत्यत्र कः इत्यत्र सुप्रत्ययः कस् इत्यस्ति कस् इष्टः कस् इत्यत्र विद्यमान सुप्रत्ययस्य रुत्वः आगच्छति रुत्वम् आगच्छति कर् इष्टः इति भवति इदानीम् अत्र हशिच इति सूत्रेण उत्वं स्यात् इत्यभिप्रायः हशिच इति सूत्रेण उत्वं कुतः तत्र हशिपरे रुत्वस्य अवर्णात् परस्य रोः उत्वं स्यात् हशिपरे इति वक्ति एवञ्च हश्वर्णस्य परे विद्यमानत्वात् अत्र रुत्वस्य उत्वं स्यात् इति भोः तत्र हश्वर्णस्य परे अविद्यमानत्वात् कथं भवति कुतः इष्टः इत्यत्र तावत् इकारः वर्तते न तु यकारः अतः तत्र कथं भवति इत्युक्ते भोः इकारः तावत् यकारस्य स्थाने आगतः एवञ्च स्थानिवद्भावं यदि आश्रयं कुर्मः स्थानिवद्भावस्य आश्रयणे तत्र यकारः भवति इति भवति एवञ्च यकारः वर्तते इति कृत्वा हश्वर्णः परे विद्यते इति कृत्वा तत्र रुत्वस्य उत्वं स्यात् इति चेत् भोः न तथा वक्तुं शक्यते कुतः अयम् अल्विधिः वर्तते अल्विधिः नाम सप्तमी तत्पुरुषः अलिविधिः अर्थात् सप्तमी यदि आश्रयं कुर्मः सप्तमी विभक्तेः आश्रयं कुर्मः तर्हि कः अर्थः भवति तस्मिन् इति निर्दिष्टे पूर्वस्य अर्थात् अलिपरे पूर्वस्य विधिः इति अलिपरे पूर्वस्य विधिः अलिपरे पूर्वस्य विधिः इत्युक्ते अत्र अलिपरे अर्थात् स्थानीभूत अलिपरे स्थानीभूत अल्वर्णः नाम यकारः तत्परे पूर्वस्य क्रियमाणविधिः
अर्थात ऋत्वस्य उत्वविधिः अर्थात अलिपरे पूर्वस्य विधिः अयम् अतः अत्र स्थानिवद्भावः नास्ति कुतः अनल्विदौ इति निषेधात् अतः स्थानिवद्भावः नास्ति इत्यभिप्रायः एवञ्च अर्थात अयमपि लोके सिद्धः वर्तते इदानीम् आदेशः भवति खलु आदेशः इदानीम् आरोपं कुर्मः इदानीं पश्यतु कश्चन यज्ञकुलं प्रति गच्छति यज्ञकुलं नाम यत्र कुत्रापि पौरोहित्यं भवति इति स्वीकुर्वन्तु कश्चन इदानीं गृहे वास्तुपूजां करोमि इति वदति तदा विठोबाचार्यः वर्तते वास्तुपूजार्थं सः गच्छति तस्य कार्यान्तरम् आसीदिति मन्यताम् कार्यान्तरं वर्तते इदानीं कार्यान्तरं वर्तते चेत् तदा किं करोति सः वदति न अहं न आगन्तुं शक्नोमि अद्य मम शिष्यः वर्तते आर्यन् महोदयः एवं मानसः वर्तते अतः द्वावपि आगच्छतः तौ एव पूजां कुर्वतः इति तदा भवन्तौ गच्छतः तदा किं भवति यदि विठोबाचार्यः आगच्छति चेत् तदा गौरव आदरादिकं कथं भवति तद्वदेव भवतामपि कुर्वन्ति तद्वदेव भवतामपि आदरः क्रियते तत्र बहु गौरवं दत्वा मञ्चस्य उपरि उपविशन्तु इत्यादि तत्र कृत्वा ते समाधानं कुर्वन्ति अर्थात् आदरपूजादिकं कुर्वन्ति भवताम् यदि विठोबाचार्यः एव आगच्छति चेत् तदा एतादृशगौरवः मिलति वा विठोबाचार्यस्य कुर्वन्ति न भवतां कृते अतः अर्थात् यदि विठोबाचार्यः नागच्छति तदा भवन्तौ एव गच्छतः तदा किं भवति तत्र गौरवाद आदरादिकं तत्र अधिकं भवति अर्थात् विठोबाचार्यस्य यत् कार्यं कर्तव्यं यत् गौरवादिकं दातव्यं तत् सर्वमपि भवतां कुर्वन्ति अर्थात् विठोबाचार्यस्य यत् गौरवादिकं भवति तस्य आरोपं भवत्सु कुर्वन्ति इत्यभिप्रायः परन्तु तत्र अनन्तरं एवमेव अन्यदपि दृष्टान्तं दातुं उदाहरणं दातुं शक्नुमः इदानीं पश्यन्तु लोके सिद्धः वर्तते लोके इदानीं कलेक्टर् इति कथ्यन्ते जानन्ति वा कलेक्टर् इति जानन्ति वा कलेक्टर् इत्युक्ते DC इति कथयन्ति IAS आफीसर् इदानीं कश्चन IAS आफीसर् वर्तते जिल्लाधिकारी सः जिल्लाधिकारी इति कथ्यन्ति तस्य सः IAS आफीसर् वर्तते तस्य ट्रान्स्फर् भवति इति मन्यतां ट्रान्स्फर् भवति तदा ट्रान्स्फर् भवति चेत् तस्मिन् स्थाने अन्यः यः कोऽपि IAS आफीसर् आगच्छति तदा पूर्वं यः IAS आफीसर् आसीत् तस्य किं कार्यमासीत् तत् सर्वमपि कार्यम् एतेनापि कर्तव्यमेव समीचीनं खलु सः किं करोति स्म तत्सर्वम् एतेनापि कर्तव्यमेव भवति एतेनापि एवञ्च एतेनापि कर्तव्यं भवति नाम तस्य पूर्वं यः आसीत् IAS आफीसर् तस्य किं कार्यम् आसीत् तत्सर्वम् एतस्मिन्नपि आरोप्यते अर्थात् एतेनापि कर्तव्यं भवति परन्तु सर्वमपि करोति परन्तु पूर्वं यः IAS आफीसर् आसीत् सः गृहकार्यमपि करोति स्म तत्कार्यम् एषः करोति वा तस्य गृहकार्यम् एषः कथं करोति न करोति एवञ्च स्थानिवद्भावः नाम तत्र स्थानिनि विद्यमानधर्माः अस्मिन् आरोप्यते परन्तु सर्वं न आरोप्यते अतः अनल्विदौ इति निषेधः अनल्विदौ इति अर्थात् सर्वमपि तत्र आरोपः न कर्तुं शक्नुमः अपि तु किञ्चित् धर्मादिकमेव आरोपितुं शक्नुमः इत्यभिप्रायः इदानीं रावणवद्वर्तते भवान् इत्युक्ते रावणे विद्यमान क्रौर्यादिकम् अस्मिन् वर्तते इत्येव अभिप्रायः अपि तु रावणे अन्येपि धर्माः विद्यन्ते मण्डोदर्याः पतित्वधर्मः विद्यते मण्डोदरी पत्नी वर्तते मण्डोदर्याः पतित्वधर्मः अस्मिन् आगच्छति वा रावणवद् विद्यते इति उक्ते
नागच्छति एवञ्च केचन धर्माः एव अत्र आरोप्यन्ते तद्वत् स्थानिवद्भावः नाम केचन धर्माः इदानीं राम य इत्यवस्थायां सुत्वमेव आश्रियते तत्र न तु ङे इति यः प्रत्ययः वर्तते स एव प्रत्ययः इति न स्वीकर्तुं शक्नुमः एवम् अभिप्रायः अवगतं खलु एवञ्च अस्य सूत्रस्य व्याख्यानम् अभवत् किञ्चित् वर्तते अत्र न तु स्थान्यलाश्रयविधौ इत्यस्ति न तु स्थान्यलाश्रयविधौ अत्र स्थानी इति कुतः उक्तवन्तः द्विरावृत्या व्याख्यानं कृतवन्तः कुतः इति चेत् यदि न तु स्थान्यलाश्रयविधौ इत्यत्र स्थानि इति यदि न वदामः तर्हि किं स्यात् न तु अलाश्रयविधौ इत्येव स्यात् न तो अलाश्रयविधौ इति यदि कथयामः तर्हि रामाय इत्यत्र दीर्घः न स्यात् कुतः इत्युक्ते रामाय इत्यवस्थायाम् अतः अङ्गस्य दीर्घः यङादौ सुपि परे एवञ्च अत्र अलमाश्रित्य विधिः क्रियते अत्र अलिपरे पूर्वस्य विधिः अलिपरे नाम यकारे परे पूर्वस्य विधिः क्रियते एवञ्च अत्रापि स्थानिवद्भावः नास्ति इति कृत्वा तदा किं स्यात् अत्र अल् नाम अल् वर्णः नाम अल् इत्युक्ते वर्णपर्यायः सः वर्णपर्यायः अल् नाम वर्णपर्यायः वर्तते अल् एवञ्च वर्णे परे पूर्वस्य दीर्घः क्रियते अतः यकारे परे पूर्वस्य दीर्घः क्रियते तत्र अलिपरे अलि विधिः अल् विधिः अलिपरे विधिः इत्यर्थः न अल् विधिः तत्र स्थानिवद्भावः नास्ति इति यदि वदामः तत्र दीर्घः न स्यात् अतः किं कुर्मः न तु स्थान्यलाश्रयविधौ इति अर्थात् अलिपरे विधिः नाम स्थानीभूत अलमाश्रित्य यदि विधिः क्रियते तत्र स्थानिवद्भावः नास्ति इदानीं स्थानीभूत अल्वर्णः नाम कः ङे इति प्रत्ययः अयं तु यकारः आदेशः वर्णः वर्तते आदेशभूतवर्णः वर्तते ङे इति प्रत्ययः स्थानीभूतः वर्णः वर्तते एवञ्च स्थानीभूत अल्वर्णमाश्रित्य यदि विधिं कुर्मः तदा किं स्यात् तत्र स्थानिवद्भावः नास्ति अत्र तु स्थानीभूत अलमाश्रित्य न कुर्मः अपि तु स्थानीभूत यः अल्वर्णः नाम ङे इति वर्णः तस्मिन् कः धर्मः विद्यते सुप्त्वधर्मः तमाश्रित्य एव कुर्मः न तु अल्वर्णस्यैव आश्रयं कृत्वा तत्र दीर्घं कुर्मः अतः तत्र स्थानिवद्भावः वर्तते तत्र दीर्घः आगच्छति अतः न तु स्थान्यलाश्रयविधौ इति स्थानी इति पदस्य आवृत्तिः आवश्यका इत्यभिप्रायः अवगतं वा एवञ्च अत्र इदानीं किं भवति अनेन सूत्रेण सुधुधुयु इति सुधुयु उपास्यः इत्यस्ति अत्र इदानीं किं भवति द्वित्वं भवति न वा इति अत्र सुधुयु इत्यस्ति सुधुयु इत्यत्र यकारः वर्तते यकारे परे अनचिच इति सूत्रेण द्वित्वं भवति इति तत्र किम् उक्तवन्तः यरः द्वित्वं भवति न तु अचि इति अच् परे विद्यमाने न भवति परन्तु अच् परे नास्ति चेत् द्वित्वं भवति परन्तु अत्र यकारः वर्तते इति कृत्वा द्वित्वं परन्तु यकारः इकारस्य स्थाने आगतः अतः किं भवति तत्र इकारः वर्तते इति कृत्वा द्वित्वं न भवति इति चेत् भोः अत्र अलिपरे विधिः अलिपरे अर्थात् स्थानीभूत अल्वर्णः नाम इकारः तस्मिन् परे पूर्वस्य द्वित्वनिषेधविधिः अतः तत्र स्थानिवद्भावः नास्ति अर्थात् यकारः स्थानिवद् न भवति अर्थात् इकारवद् न भवति अतः द्वित्वम् आगच्छति एव इत्यभिप्रायः एवम् अवगतं खलु एवं द्वित्वम् आगच्छत्येव इत्युक्ते तत्र इतोपि न समाप्तम् इत्युक्ते तत्र निषेधः न शङ्कनीयः कुतः तत्रापि अल्विधावपि स्थानिवद्भावः वर्तते इति सूत्रं प्रवर्तते अच परस्मिन् पूर्वविधौ इति अल्विद्यर्थमिदम् इति कथयति अर्थात् अल्विधावपि स्थानिवद्भावः वर्तते इत्यभिप्रायः कथमिति श्वः पश्यामः भवतु अद्य अलम्
ಹರಯೇ